Bhagavad Gita, Chapter 7, Text 22. Sa taya taya sataya sataya shraddhaya shraddhaya sataya shraddhaya sataya shraddhaya yuktas yuktas sataya shraddhaya yuktas sataya shraddhaya yuktas sataya shraddhaya yuktas tasya tasya आराधनम् आराधनम् तस्याराधनम् तस्याराधनम् इहते ईहते तस्याराधनम् ईहते तस्याराधनम् ईहते तस्याराधनम् ईहते सतया श्रद्धया युक्तस् तस्याराधनमीहते सतया श्रद्धया युक्तस् तस्याराधनमिहते सतया श्रद्धया युक्तस् तस्याराधनमीहते लभते लभते च लभते च ततः ततः लभते च ततः लभते च ततः लभते च ततः कामान् कामान् लभते च ततः कामान् लभते च ततः कामान् लभते च ततः कामान् मय्याैव विहितान् विहितान् हि तान् तान् विहितान् हितान् विहितान् हितान् विहितान् हितान् मयैव विहितान् हितान् मयैव विहितान् हितान् मयैव विहितान् हितान् लभते च ततः कामान् मया इव विहितान् हितान् लभते च ततः कामान् मया इव विहितान् हितान् लभते च ततः कामान् मया इव विहितान् हितान् सतया श्रद्धया युक्तस् तस्याराधनमीहते लभते च ततः कामान् मया इव विहितान् हितान् सतया श्रद्धया युक्तस् तस्याराधनमीहते लभते च ततः कामान् मया इव विहितान् हितान् सतया श्रद्धया युक्तस् तस्याराधनमीहते लभते च ततः कामान् मया इव विहितान् हितान्। हरे कृष्ण।